मान्याः सुधीयः नमो नमः। अद्य वयं पुनः मिलिताः स्मः द्वादिप्रकरणे तिङन्तपाठे। यः विधिलिङ्लकारस्य प्रथमपुरुषे त्रिषु अपि वचनेषु रूपाणि साधितानि आसन्। अद्य प्रथमम् अवशिष्टानां रूपाणां साधनं क्रियते। तदनन्तरं सूत्राणां याः व्याख्येयाः पङ्क्तयः सन्ति तासां व्याख्यानं करिष्यते। भूधातोः विधिलिङि मध्यमपुरुषैकवचने सिपि अनुबन्धलोपे लड्वत् रूपं साधनीयं। यथा लटि तथा भव सि इति साधयित्वा तदनन्तरं सेः इकारस्य इतश्च इति सूत्रेण लोपो विधेयः। भव स अस्याम् अवस्थायां यासुडागमो विधेयः। यासुट् परस्मैपदेषु धातो निच लिंगादेशः यः सिप् तस्य यासुडागमो भवति। यतो हि अयं परस्मैपदसंज्ञकः वर्तते। टित्वात् तदादौ स्थितौ भव यास स अस्याम् अवस्थायाम् अत्र प्रत्यये तकार थकाराभावात् सुडागमो नास्ति। यासः सकारस्य लिङः शलोपो नन्त्यस्य इति सूत्रेण लोपो विधेयः। भव या स इति स्थितौ भव इति अवकारोत्तरवर्तीयः अकारः तस्मात् परः यः या सार्वधातुकावयवः तस्य इ आदेशो भवति। इ आदेशे कृते भव इय स इति रूपं जातम्। अकारस्य इकारस्य च उभयोः स्थाने गुणः एकादेशः। भवेय स यकारस्य लोपो व्योर्बलि इति लोपः। भवेस् इति रूपम् अवशिष्टम्। तिङन्तत्वात् अस्य पदसंज्ञा पदान्तत्वात् सकारस्य रूपं रेफस्य विसर्गः भवेः इति रूपसिद्धिः। एवं द्विवचने लड्वत् भव थस् इति साधयित्वा थसः स्थाने तान्तन् तस्थस्थमिपां तान्तन् तामः इति सूत्रेण तम् आदेशो विधेयः। भवतम् इति स्थितौ यासुडागमः अत्र तकारस्य सुडागमश्च विधेयः। तदा रूपं भवति भव यास स तम सकारद्वयस्यापि लिङः सलोपो नन्त्यस्य इति सूत्रेण लोपः। भव या तम या इत्यस्य इ आदेशः आद्गुणः इति गुणः यकार लोपः भवेतम् इति रूपसिद्धि। एवमेव बहुवचने इयमेव प्रक्रिया। तत्र थस्य स्थाने त आदेशो भवति इति भवेत इति रूपं सिद्ध्यति। उत्तम पुरुषैकवचने मिपः स्थाने तस्थस्थमिपां तान्तन् तामः इति सूत्रेण अमादेशः। भव अम् इति स्थितौ यासुडागमः। भव यास अम् यासः सकारस्य लोपः। भव या अम् अकारात् परस्य या शब्दस्य अतुयेयः इति इ आदेशः। भव इय अम् आद्गुणः भवेय अम्। अत्र यकार लोपो नास्ति वल्पर्कत्वाभावात्। अतः वर्ण सम्मेलनं जायते तदा रूपं भवति भवेयम्। एवं उत्तम पुरुष द्विवचने वसि
भव वस् इति सिद्ध्यनन्तरं सकारस्य लोपः नित्यङ् इति सूत्रेण। सकार लोपे भव व इति स्थितौ यासु डागमे यासुटः सकारस्य लिंगः सलोपो नन्त्यस्य इति लोपे या इत्यस्य स्थाने अतोययः इति इ आदेशे आद्गुणः इति गुणे भवेयव इत्यत्र यकार लोपः रूपं जातं भवेव। एवमेव उत्तम पुरुष बहुवचने मसः सकारस्य नित्यङ्गितः इति लोपे भव म इति स्थितौ यासु डागमे यासुटः सकारस्य लोपे या इत्यस्य इ आदेशे गुणे यकार लोपे भवे म इति रूपं जायते। एवं च त्रिषु अपि पुरुषेषु सर्वाणि रूपाणि अस्माभिः साधितानि तथा ही भूधातोः विधि लङि लकारे प्रथम पुरुषे भवेत् भवेतां भवेयुः मध्यम पुरुषे भवेः भवेतं भवेत उत्तम पुरुषे भवेयं भवेव भवेम इति रूपाणि जायन्ते। इदानीं सूत्रेषु व्याख्यातव्याः याः काश्चन पंक्तयः सन्ति तासां संक्षेपतः व्याख्यानम् अस्माभिः श्रोतव्यम्। सर्वप्रथमं यासुट् परस्मैपदेषु दात्तो ङिच्च सूत्रस्य अर्थस्तु कृतः लिंगः परस्मैपदानां यासुडागमः स्यात् स च उदात्तो ङिच्च। लिंगादेशाः परस्मैपद संज्ञकाः ये प्रत्ययाः सन्ति इति वादयः तेषां यासुट् आगमो भवति स च आगमः आगमाः अनुदात्ताः इति बाधित्वा उदात्तो भवति तस्य च ङित्वम् अपि विधीयते ङिच्च। अत्र पंक्तिर्वर्तते ङित्वोक्तेर्ज्ञायते क्वचिदनुबन्ध कार्येपि अनल विधौ इति प्रतिषेध इति। इयं पंक्तिः व्याख्यातव्या विचारणीयम्। यासुटः ङित्वं किमर्थम्? यासुट् आगमः अस्ति तस्य आगमस्य ङित्वेन किमपि प्रयोजनं नास्ति यतोहि आगमे परे गुणवृद्ध्यादिकं न विधीयते अतएव तस्य निषेधोपि आगमे परे न भवति। गुणवृद्ध्यादिकं भवति सार्वधातुके आर्धधातुके प्रत्यये परे अतः किङिति च इति निषेधोपि किति ङिति गिति सार्वधातुके आर्धधातुके प्रत्यये परे भवति। किङिति च इति सूत्रस्य वृत्तिरस्ति गित् कित् ङिन् निमित्ते इग लक्षणे गुणवृद्धिः न स्तः। गित् कित् ङित् यह प्रत्ययः सार्वधातुक संज्ञको वा आर्धधातुक संज्ञको वा तन्निमित्ता तम प्रत्ययं निमित्तीकृत्य प्राप्ता या वृद्धि यह गुणः ते गुणवृद्धि न भवतः इति सूत्रस्य अर्थः। तर्हि यासुटः ङित्वं किमर्थम्? तत्र उक्तमपि आसीत् अनर्थक्यात् तदङ्गेषु। यासुटः आगमस्य ङित्वं तु सप्रयोजनं नास्ति तस्य ङित्वस्य प्रयोजनम् अस्ति आगमिनः ङित्व विधानम्। आगमस्य अवयवस्य ङित्वं निष्प्रयोजनं सत् तत् ङित्वं परिश्राम्यति विश्राम्यति आगमिनि अवयविनि प्रत्यये। यासुटः ङित्वात् यासुट् यस्य अवयवः सः ङित् भवति। यासुट् कस्य अवयवः? लिंगादेशस्य परस्मैपदसंज्ञकस्य तिवादेः। तसः तिवादिः ङित् भवति यासुटस्य ङित्वेन। यासुट् आगमः अस्ति तिवादिः आगमी वर्तते
तो आगमस्य यासुटः ङित्वात् कः ङित् भवति तिवादिः अवयवी आगमः अति आगमी आगमी ङित् भवति तेन च ङित्वेन किङिति च इत्यादिभिः सूत्रैः गुणवृद्ध्यादि निषेध कार्यं प्रवर्तते स्तुयात् इत्यादौ वृद्धेर निषेधो भवति उतो वृद्धेर लुकि हलि इति सूत्रेण प्राप्तायाः वृद्धेः निषेधः क्रियते किंति च इति सूत्रेण किन्तु अत्र विचारो विधेयः यत् तिवादीनां ङित्वार्थं यासुटः ङिद्वचनम् अनर्थकम् कुतः अनर्थकम् यतो हि लिंगादेशः यः तिवादिः स तु स्थानिबद्ध भावेनैव ङित् भवति लिंग लकारः स्थानी ङित् वर्तते तस्य लिंगः स्थाने ये आदेशाः तिवादयः तेपि स्थानिबद्ध भावेन स्थानिबद्ध आदेशो नल्विधौ इति सूत्रेण स्थानिबद्ध भावेन ङितो भविष्यन्ति ते तु स्थानिबद्ध भावेनैव ङितः सन्ति अतः किमर्थं तिवादीनां ङित्वार्थं यासुटो ङिद्वचनम् इति प्रश्नः उपस्थितो भवति प्रश्नस्य उत्तरम् अस्ति यत् स्थानिपदादेशः इति सूत्रेण प्राप्तस्य स्थानिपद भावस्य निषेधोपि वर्तते अनल विधौ न तो स्थान्यलाश्रय विधौ स्थानी यः प्रत्ययः तस्य यः अवयवः स्थान्यवयवः तदाश्रयो यो विधिः तस्मिन् विधौ स्थानिबद्ध भावो न भवति अत्र किङिति च इति विधिः अलाश्रय विधिः वर्तते यतो हि स्थानी वर्तते लिंग तस्य अवयवः अल वर्तते नकारः तस्य नकारस्य इत्वेन आश्रयणं वर्तते किङिति च इति विधौ अतः किङिति च इति विधिः अलाश्रय विधिः अस्ति तस्मिन् अलाश्रय विधौ कर्तव्ये स्थानिबद्ध भावो न भवति अतः किङिति च इति सूत्रेण निषेधे कर्तव्ये स्थानिबद्ध भावस्य अनल विधौ इत्यनेन निषेधात् स्थानिवत्वा भावे तिवादीनां ङित्वार्थं यासुटो ङिद्वचनम् आवश्यकम् इति वक्तुं शक्यते न स्थानिबद्ध भावेन तिवादीनां ङित्वं न संभवति कुतो न संभवति त अनल विधौ इति सूत्रेण स्थानिवत्व निषेधात् अतः तिवादीनां लिंगादेशानां ङित्वार्थं यासुटो ङिद्वचनम् आवश्यकम् अस्ति इति भवद्भिः वक्तुं शक्यते किन्तु तत्रापि वक्तव्यं यद्यपि अनल विधौ इति निषेधः वर्तते तथापि स निषेधः अनुबंध कार्येषु न प्रवर्तते कुतो न प्रवर्तते यतो हि घू मास् था गा पा जातिसां हलि अनेन सूत्रेण किति ङिति आर्धातुके प्रत्यये परतः भूसंज्ञकानां मास्थादीनां च धातूनां ईत्वं विहितम् तस्य च ईत्वस्य निषेधः कृतः न ल्यपि इति सूत्रेण न ल्यपि इति सूत्रेण क्त्वः आदेशः यः ल्यप तस्मिन् परे घुमास्था इत्यादि सूत्रेण प्राप्तं यत् ईत्वं तन् न भवति इति उच्यते अवगतम् घुमास्थादिना सूत्रेण ईत्वं विहितं कुत्र किति प्रत्यये परे तस्य ईत्वस्य निषेधः कृतः न ल्यपि इति सूत्रेण
कुत्र ल्यपि प्रत्यये परतः। यदि अनल विधौ इति निषेधः अत्र प्रवर्तेत, अलाश्रय विधौ स्थानिवद् भावो न भवति इति निषेधः यदि अत्र प्रवर्तेत, तदा तु क्त्वा प्रत्यये यत् कित्वं तत् कित्वं स्थानिवद् भावेन ल्यपि नैव आगमिष्यति। तदा ल्यप् प्रत्ययः किदेव न भविष्यति। यदा ल्यप् कित् नास्ति तदा तस्मिन् परे ईत्वस्य प्राप्तिरेव न भविष्यति। यतोहि ईत्वं भवति किति प्रत्यये परे। ल्यप् आदेशः अस्ति, अयं किद् भवितुम् अर्हति स्थानिवद् भावेन, किन्तु तस्य तु अनल विधौ इति निषेधः उच्यते। अत्रापि अलः आश्रयणं वर्तते, ककारस्य नकारस्य इत्वरूपेण आश्रयणं वर्तते इति ङिति अर्धातुके। अलाश्रयत्वात् घूमास्था इति सूत्रेण इत्वे कर्तव्ये स्थानिवद् भावो न भविष्यति अनल विधौ इति निषेधात्। स्थानिवत्वस्य अभावे ल्यप् प्रत्ययः कित् नास्ति। यदा ल्यप् किदेव नास्ति तदा तस्मिन् परे ईत्वस्य प्राप्तिरेव नास्ति। यदा ईत्वस्य प्राप्तिरेव नास्ति तदा न ल्यपि इति सूत्रेण निषेधः किमर्थः कृतः। निषेधो व्यर्थो जातः, जातो न वा। तन्निषेधः व्यर्थः जातः तो किं व्यर्थः मन्यताम्? नहीं, अस्मिन् शास्त्रे किमपि व्यर्थं नास्ति। न ल्यपि इति निषेध शास्त्रं व्यर्थं शत ज्ञापयति। किं ज्ञापयति? अनुबंध कार्येषु अनल विधौ इति निषेधो न प्रवर्तते इति ज्ञापयति। यत्र अलः अनुबंधत्वेन इत्वेन आश्रयणम् अस्ति तस्मिन् कार्ये अनल विधौ इति निषेधो न प्रवर्तते। घुमास्था इति सूत्रे ङ्कारस्य ककारस्य अलः इत्वेन आश्रयणम् अस्ति, अतः इदम् अनुबंध कार्यम्। अनुबंध कार्ये कर्तव्ये स्थानिवत्वस्य निषेधो न भवति अनल विधौ इत्यनेन। अतः अनल विधौ इत्यस्य अप्रवृत्त्या स्थानिवत्वेन क्त्वा प्रत्यये यत् कित्वं तत् कित्वं ल्यपि आगमिष्यति। ल्यप् अपि कित् भविष्यति। कित्वात् तस्मिन् परे ईत्वस्य प्राप्तिर् भविष्यति। अतः तन्निषेधार्थं न ल्यपि इति सूत्रं कृतं। इति सूत्रं सार्थकं संजातम्। न ल्यपि इति सूत्रेण किं ज्ञापितम्? अनुबंध कार्येषु अनल विधौ इति निषेधो न प्रवर्तते। अत्रापि किङिति च इति कार्यम् अनुबंध कार्यम्। अत्रापि तथैव नकारस्य ककारस्य च अलः इत्वेन आश्रयणम् अस्ति। अनुबंध कार्यमिदम्। अस्मिन् गुण निषेध वृद्धि निषेध विधौ अनल विधौ इत्यस्य प्रवृत्तिर् न भविष्यति। अनल विधौ इत्यस्य अप्रवृत्त्या स्थानिवद् भावो भविष्यति। स्थानिवद् भावेन किं भविष्यति? लिङ्गः यत् ङित्वं तत् तिवादौ आगमिष्यति। तर्हि तिवादयः स्वतः एव ङितः सन्ति। किमर्थं यासुतो ङिद्वचनम् इति प्रश्नः यथावत् वर्तमान एव अस्ति। तस्य प्रश्नस्य उत्तरं दीयते अनेन वचनेन। तस्य प्रश्नस्य इदम् उत्तरं किं? ङित्वोक्तेर्ज्ञायते। यासुतो ङिद्वचनं यत् कृतं यासुट् परस्मैपदेषु धातो ङिच्च इति। अनेन ङिच्च इति वचनेनापि व्यर्थेन सता ज्ञाप्यते।
इदमपि ज्ञापकम् यथा न ल्यपि इति सूत्रम व्यर्थम सज ज्ञापकम अनुबंध कार्येषु अनल विधौ इति निषेधो न प्रवर्तते तथैव इदम यासुतो ङिद वचनम अपि व्यर्थम सज ज्ञापकम कस्य अर्थस्य ज्ञापकम क्वचित् अनुबंध कार्येपि अनल विधौ इति निषेधः प्रवर्तते न ल्यपि इति सूत्रेण यत् ज्ञापितं तत्र संकोचः क्रियते अनेन ज्ञापनेन क्वचित् क्वचित् अनुबंध कार्ये अपि अनल विधौ इति निषेधः प्रवर्तते किंति च इत्यस्मिन् अनुबंध कार्ये कर्तव्ये अनल विधौ इति निषेधस्य प्रवृत्त्या लिङः यत् ङित्वं तद् ङित्वं तिवादिषु नैव आगमिष्यति अतः तिवादीनां ङित्वार्थं यासुतो ङिदवचनं सार्थकं संजातम् सार्थकता संजाता अस्य वचनस्य ङिच्च इति वचनस्य ज्ञातं यासुतो ङिदवचनं ज्ञापकं कस्य अर्थस्य ज्ञापकं क्वचित् अनुबंध कार्येपि अनल विधौ इति निषेधः प्रवर्तते तेन यद्यपि किङिति च इति सूत्रम् अनुबंध कार्यम् अलाश्रय विधिः तथापि अस्मिन् कार्ये कर्तव्ये किं भविष्यति अनल विधौ इति निषेधस्य प्रवृत्तिर्भविष्यति निषेध प्रवृत्त्या स्थानिवत्वाभावे तिवादयः ङितो न स्युः तेषां ङित्वार्थं यासुतो ङिदवचनम् आवश्यकम् तो इदानीं सार्थकं जातम् इदं वचनम् परन्तु पुनरपि वक्तुं शक्यते यत् द्विवचने ये प्रत्ययाः लिंगादेशाः तस् थस् वसः बहुवचने च ये प्रत्ययाः झि थ मसः एतेषां प्रत्ययानां भवतु नाम स्थानिवद् भावेन ङित्वम् अस्मिन् ज्ञापने स्वीकृते अनुबंध कार्ये क्वचित् अनल विधौ इति निषेधः प्रवर्तते इति ज्ञापने स्वीकृते स्थानिवद् भावेन द्विवचन संज्ञकानां बहुवचन संज्ञकानां च लिंगादेशानां भवतु ङित्वं ते तु ङितः भवितुम् अर्हन्ति स्थानिवद् भावेन द्विवचन संज्ञकाः बहुवचन संज्ञकाः प्रत्ययाः ङितो भवितुम् अर्हन्ति किन्तु एकवचन संज्ञकाः ये प्रत्ययाः सन्ति तिप् सिप् मिपः एतेषां प्रत्ययानां तु स्थानिवत्वेनापि ङित्वं न संभवति कुतः न संभवति यतो हि एते पितः सन्ति भाष्यकृता भगवता उक्तमस्ति पिच्च ङिन्न ङिच्च पिन्न एतेषां पित्वं तु औपदेशिकम् अस्ति स्वयं भगवता सूत्रकृता एतेषां पित्वम् उपदिष्टं तिप् सिप् मिप् इति उच्चार्य ङित्वं तु आतिदेशिकं स्थानिवद् भावेनैव प्राप्तुम् इष्यते यत् पिद् भवति तत् ङित् न भवति पिच्च ङिन्न इति वचनात् यत्र औपदेशिकं पित्वं तत् कथमपि स्थानिवद् भावेन ङित् भवितुं नार्हति तो यदा तिप्सिप् मिपां स्थानिवद् भावेन ङित्वं भवितुं न शक्यते तदा तेषां ङित्वार्थं यासुतो ङिदवचनं तु आवश्यकम् एव अपरिहार्यम् एव अनिवार्यम् एव व्यर्थम् एव नास्ति यदा व्यर्थं नास्ति तदा कथं ज्ञापकं भविष्यति
ज्ञापकम किम भवति यद व्यर्थम स्यात् व्यर्थम सज ज्ञापयति। यदि यासुतो ङित वचनम व्यर्थम स्यात् कदा व्यर्थम स्यात् यदा स्थानिवद् भावेन सर्वे लिंगादेशाः ङितः स्युः तदा ङित वचनम व्यर्थम स्यात्। परंतु स्थानिवद् भावेन द्विवचन संज्ञकाः बहुवचन संज्ञकाः प्रत्ययाः भवन्तु ङितः एक वचन संज्ञकाः प्रत्ययास्तु ङितो भवितुं नार्हन्ति यतोहि एते उपदेशे पितः सन्ति उपदेशिकं यत्पित्वं तद बाधकं भविष्यति आतिदेशिकस्य ङित्वस्य पिच्च गिन्न इति भाष्य वचनात् एते कथमपि ङितो भवितुं नार्हन्ति स्थानिवद् भावेन। अतः एतेषां ङित्वार्थं यासुतो ङित वचनम् आवश्यकम् अस्ति। अतः ज्ञापकं कथम् इति प्रश्नः पुनरपि उपस्थितः। भवता यदुक्तं ङित्वोक्तेर्ज्ञायते यासुठ ङिच्च इति वचनात् ज्ञाप्यते क्वचित् अनुबन्धकार्येऽपि अनल्विधौ इति प्रतिषेधः इति तत् कथम्। यासुतो ङित वचनं व्यर्थं नास्ति अतएव ज्ञापकं भवितुं नार्हति। अतः अस्य प्रश्नस्य समाधानार्थम् उक्तं ग्रन्थकृता श्नादेशस्य शानचः षित्वम् अपि इह लिंगम् इह अस्मिन् अर्थे क्वचित् अनुबंध कार्येपि अनल्विधौ इति प्रतिषेधः प्रवर्तते इत्यस्मिन् अर्थे यत् यासुतो ङित वचनेन ज्ञापितम् अस्मिन्नेव अर्थे श्नः श्नादेशस्य शानचः षित्वम् अपि लिंगं ज्ञापकम्। अस्य अर्थस्य ज्ञापकम् अन्यदपि वचनम् अस्ति। यदि अत्र सन्दिह्यते तर्हि एतस्य ज्ञापनार्थम् अन्यद् वचनम् अस्ति। तत् किमस्ति हलः श्नः शानझौ इति सूत्रेण भगवता हलः परस्य श्न विकरणस्य स्थाने शानच् आदेशो विहितः। अत्र प्रश्नः अस्ति श्ना स्थानी वर्तते सः षित् अस्ति श्ना प्रत्यये शकारस्य इति संज्ञा वर्तते लशक्व तद्धिते तद्धित वर्ज प्रत्ययाद्याः लशक वर्गाः इतः स्युः तद्धित भिन्नः प्रत्ययः श्ना प्रत्ययः तस्य आदिः शकारः तस्य इति संज्ञा अस्ति श्ना प्रत्ययः षित् वर्तते। तस्य श्नः स्थाने आदेशः कृतः अस्ति शानच्। अत्र प्रश्नः शानचः षित्वं किमर्थम् श्नः स्थाने आनच् क्रियताम् स्थानी श्ना षित् वर्तते तस्य आदेशः आनच् स्थानिवद् भावेन षित् भविष्यति। तो यथा श्ना प्रत्ययस्य षित्वम् अस्ति तथा शानचः षित्वस्य आवश्यकता नास्ति। स्थानिनः षित्वादेव आदेशोऽपि स्थानिवद् भावेन षित् भविष्यत्येव। षित्व प्रयुक्तं यत् कार्यं तत् कार्यं भविष्यति एव। तिंशित् सार्वधातुकम् इत्यादि षित्वात् सार्वधातुक संज्ञा भवति सा सार्वधातुक संज्ञा आनचोऽपि भविष्यति स्थानिवद् भावेन षित्वात्। अतः शानचः षित्करणं व्यर्थं संजातं तदपि व्यर्थं सत् इदम् इमम् एव अर्थं ज्ञापयति। कम अर्थं क्वचित् अनुबंध कार्येऽपि अनल्विधौ इति निषेधः प्रवर्तते इत्यर्थं ज्ञापयति। अयम् अर्थः ज्ञापितः। कः अर्थः क्वचित् अनुबंध कार्येऽपि अनल्विधौ इति निषेधः प्रवर्तते। अनल्विधौ इति निषेधस्य प्रवृत्त्या यासुतो ङित वचनम् आवश्यकम्।
स्थानिवद् भावेन ङित्वम् आयातुं न शक्यते। अतः लिंगादेशानां परस्मैपदसंज्ञकानां प्रत्ययानां ङित्वार्थं यासुतो ङिद्वचनम् आवश्यकम्। ज्ञापनस्य फलम् अपि भवति, अन्यत्र फलं भवति। अनेन अर्थेन यद् ज्ञापितं तेन ज्ञापनेन अयं तु स्वांशे चरितार्थः संजातः, परन्तु तस्य फलं किं? अन्यत्र तस्य फलं देयं भवति। अयम् अर्थः यः ज्ञापितः क्वचित् अनुबंध कार्येपि अनल्विधौ इति निषेधः प्रवर्तते इति अस्य ज्ञापनस्य किं फलम्? स्वांशे तु चरितार्थः संजातः शानचः षित्वं वा यासुतो ङित्वं वा, किन्तु अस्य ज्ञापनस्य फलम् अपि दर्शनीयम्। तत् फलं किम्? तत् फलं तु अस्माभिः अधीतम् एव। वक्ष्यमाणा इत्यत्र ङीपः निवृत्तिरूपं फलम्। ङीपः निवृत्तिरूपं फलम् अस्माभिः पठितं पूर्वमेव। स्मर्यते न वा? वक्ष्यमाणा वच धातोः दृटि लकारे कर्मणि लिट् लकारो वर्तते। वच धातोः कर्मणि लिट् वर्तते। तस्य लिटः स्थाने शानजादेशः आत्मनेपद संज्ञकः। यतो हि भावकर्मणो आत्मनेपदं भवति। भावकर्मणो इति सूत्रेण भावे कर्मणि च लकारे आत्मनेपदं भवति। आत्मनेपद संज्ञकाः लादेशाः भवन्ति। तल्लिटः स्थाने अत्र तौ सत् इति सूत्रेण सत् संज्ञकः, लिटः सद्वा इति सूत्रेण शानजादेशः। कर्मणि आत्मनेपद विधानात् आत्मनेपद संज्ञकः शानजादेशो भवति। परस्मैपदे शता भवति, आत्मनेपदे शानच भवति। लटः शत्रिशानचाव प्रथमा समानाधिकरणे लटः स्थाने शत्रिशानचौ भवतः, तत्र शता भवति। परस्मैपदे शानच भवति आत्मनेपदे। तथैव लृटः सद्वा इति सूत्रेणापि लृटः स्थाने भवति। शता अपि भवति, शानच अपि भवति। तो यतो हि अत्र कर्मणि लकारः वर्तते, लृट् लकारः, अतः भावकर्मणो इति आत्मनेपद विधानात् लृटः स्थाने शानजादेशः अस्ति। शानचि अनुबंध लोपे आन इति अवशिष्यते। वच आन। लृटि स्यः प्रत्ययो भवति, स्यः तासील लृटोः, स्यः प्रत्यय कृते वच स्य आन। वचः चकारस्य कुत्वं कुः, ककारात् परस्य सकारस्य षत्वं, ककार शकारयोः योगे षकारः जायते। वक्ष्य आन। आने मुख इति सूत्रेण आने परे अकारान्तस्य वक्ष्य इत्यस्य मुगागमः कित्वात् अन्तावयवो भवति। वक्ष्यम आन। सम्मेलने वक्ष्यमान नकारस्य अट्कुभाङ् इति णत्वे वक्ष्यमाण इति रूपं जायते। तस्मात् वक्ष्यमाण शब्दात् स्त्रीत्व विवक्षायां टापि वक्ष्यमाणा इति रूपं भवति। यत्र ङीबभावः फलम्। अस्य ज्ञापनस्य फलं वक्ष्यमाणा इत्यत्र ङीबभावः। क्वचित् अनुबंध कार्येपि अनल्विधौ इति निषेधः प्रवर्तते। अस्य ज्ञापनस्य फलं किं? वक्ष्यमाणा इत्यत्र ङीप् न भवति। अन्यथा यदि इदं ज्ञापनं न स्यात् तर्हि तदा किं स्यात्? लिटः स्थाने आदेशः अस्ति शानच्, लिट् लकारः वर्तते उगिच्च टिच्च,
ऋकारस्य संज्ञा वर्तते, ऋकारः उक् वर्तते, अतः लृट् लकारः उगित् वर्तते। लृटि टकारस्य संज्ञा वर्तते, अतः लृट् लकारः टित् वर्तते। तो स्थानीयः लृट् स उगित् अपि वर्तते, टित् अपि वर्तते। तो स्थानिवद् भावेन स्थानिनि लृटि यत् उगित्वं टित्वं तत् आदेशे शानचि आगमिष्यति। तर्हि शानच् प्रत्ययः अपि उगिदन्तः। शानच् प्रत्ययः उगित्, वक्ष्यमाण शब्दः उगिदन्तः। शानच् प्रत्ययः टित्, वक्ष्यमाण शब्दः टिदन्तः भविष्यति। तो उगिदन्तत्वात् उगितश्च इति सूत्रेण ङीप् प्राप्तः, टिदन्तत्वात् टिड्ढाणय द्वैषाच् ठक् ठञ् कञ् क्वरपः इति सूत्रेण ङीप् प्राप्तः। सः कस्मात् न भवति? सः अस्मादेव कारणात् न भवति। यद् ज्ञापितम् क्वचित् अनुबन्ध कार्येपि अनल् विधौ इति निषेधः प्रवर्तते इति। तो यद्यपि उगितश्च इति ङीप्, टिड्ढाणय इति ङीप् अनुबन्ध कार्यं, तथापि अस्मिन् अनुबन्ध कार्ये अनल् विधौ इति निषेधस्य अप्रवृत्त्या निषेधस्य प्रवृत्त्या निषेधः प्रवर्तते। अनुबन्ध अनल् विधौ इति निषेधस्य प्रवृत्त्या स्थानिवद् भावो न भवति। स्थानिवद् भावस्य अभावे शानच् प्रत्ययः न उगित् वर्तते न टित् वर्तते। अतः वक्ष्यमाण शब्दस्य उगिदन्तत्वाभावात् टिदन्तत्वाभावात् ङीप् न भवति। केनापि सूत्रेण न भवति, अपितु टाप् एव भवति। टापि कृते वक्ष्यमाणा इति रूपसिद्धिः इति पूर्वम् अधीतमेव अस्माभिः। एवं च यासुट् परस्मैपदेषु दात्ते दात्तो ङिच्च अस्मिन् सूत्रे या पंक्तिः सा पंक्तिः अद्य व्याख्याता। एवं अन्येषु अपि सूत्रेषु पंक्तयः सन्ति, ताः यथाक्रमम् अग्रिमेषु पाठेषु व्याख्यास्यन्ते। ओम शान्तिः शान्तिः शान्तिः।